अथ एकादशस्कन्धः दशमोत्सवः। श्रीभगवानुवाच वयोदितेष्वहिता स्वधर्मेषु मदाश्रय वर्णाश्रमकुलाचार माकात्मा समाचरेत् अन्वीक्षेद विशुद्धात्मा देहिनां विषयात्मनां गुणेषु तत्त्वध्यानेन सर्वारम्भ विपर्यय सुप्तस्य सर्वविषयालोक ध्यायतो वा मनोरथ नानात्मकत्वद्विफलास्तथा भेदात्मधिर्गुणैः निवृत्तं कर्म सेवेता प्रवृत्तं मत्परस्त्यजित् जिज्ञासयां प्रवृत्तो यो नात्रियेत कर्मचोदनां यमानभिक्षं सेवेत नियमान् मत्परः क्वचित् मदविज्ञं गुरुं शान्तामुपासित मदात्मकम् अमात्म्यामत्सरो दक्ष निर्ममो दृढसौहृदा असत्परार्थजिज्ञासो रणसूया रमोगवाग जायापत्यगृहक्षेत्रा सुदना द्रविणादिषु उदासीन समं पश्यन् सर्वे स्वार्थविमात्मनः विलक्षणः स्थूलसूक्ष्मात् देहदात्मदिक्स्वदिक् यथाग्निर्दारुणोदया दाहकोऽन्या प्रकाशकः निरोधतपण्यानुगृहन् नानात्वं तद्कृतान् गुणान् अन्तःप्रविष्टादत्त एवं देहगुणापरः योषो गुणगणैर्विरचितो देहोऽयं पुरुषस्य संसारस्तन्निबन्धोऽयं पुंसो विद्याच्चिदात्मनः तस्मात् जिज्ञासयात्मानमात्मस्थं केवलं परं सङ्गस्य निरनेसेतदस्तबुद्धिं यथाक्रमम् आचार्योरणिनाद्य चन्दन्ति शीतराणिः तत्सान्दनं प्रवचनं विद्यासन्ति सुखावः वैशारदेशातिविशुद्धबुद्धिर्धुनोति मायां गुणसंप्रसूतां गुणांश्च सन्दैयदात्ममेतद् स्वयं च साम्यत्यस्म्यदेथाग्निः अथैकं कर्मकर्तॄणां भोक्तॄणां सुखदुःखयो नानत्वमथ नित्यत्वं लोककालागमात्मनवान् मन्यसे सर्वभावानां संस्थां ह्योत्पत्तिके यथा तत्तद्दाकृतिभेदेन जायते विद्यते तदे एवमप्यङ्ग सर्वेषां देहिनां देहयोगता कालावयस सन्ति भावा जन्मादयो सकृत् अत्रापि कर्मणां क्रतो रसतन्त्रं च लक्ष्यते भोक्तुश्च सुखदुःखयो कोऽन्वर्थो संभजेत् न देहिनं सुखं किञ्चित् विद्यते विदधामपि तथा च दुःखं मूढानां विप्रधां करणं वरं यदा प्राप्तिं विधातं च जानन्ति सुखदुःखयो त्यप्यत्यनपतिर्योगं मृत्युर्न प्रभवति यथा कुन्वर्थ सुख इत्येवं कामो वा मृतिरन्तिके अघातं नियमानस्य अवध्यस्येव चतुष्टिदः श्रुतं च दृष्टवदुष्टम् पर्शसूयत्यव्यव्यवि बहुवन्तयकात्मतद् कृषिवच्चापि निष्फलम् अन्तरायैरभवितो यदि धर्मः सुनिश्चिता तेनाभिनिदितं स्थानं यदा गच्छति तत्शृणु इष्टेव देवता यज्ञे स्वर्लोकं याति यज्ञिका भुञ्जिता देवतत्र भोगान् दिव्यं निजार्जितान् स्वपुण्योपचितो शुभ्रे विमानः वगीयते गन्धर्वे हनुमध्ये देवीनां हृदये सदृग् स्त्रिवी कामगयानेन किङ्किणी जालमालिना क्रीडन्न वेदमात्मानं सुरा क्रीडे निभृता तावत् प्रमोदते स्वार्थे यावत् सुपुण्यं समाप्यते क्षीणपुण्यपतच्चरवागाच्छिनत कालजालितः नित्यधर्मरतः सङ्गादशतं बाधितेन्द्रिया कामात्मा कृपणो लब्धस्त्रैणभूत भींसका पशूनां विविधान् लभ्य प्रेतभूतगणानि यजन नरकानवसो जन्तुर्गत्वा यत्तिर्वणं तमः कर्माणि दुःखतर्काणि कुर्वन्ते न दैवुना देहवा भजते तत्र किं सुखं मर्दधर्मिणा लोकानां लोकपालानां निर्भयं कल्पजीविनां ब्रह्मणोऽपि भयं मत्तो द्विपरार्धपरायुषः गुणा सृजते कर्माणि गुणो सृजते गुणान् जीवस्तु गुणसंयुक्तो भुङ्क्ते कर्मफलान्यशो यावत् गुणवैषम्यं तावन्नानत्वमात्मना नानत्वमात्मनो यावत् पारतन्त्रं तदैव हि यावदस्य स्वतन्त्रत्वं यावत् ईश्वरतो भयं यायेत संपेश्वरस्ते मुह्यन्ते सुतार्पिता कालात्मकमो लोको स्वभावो धर्म एव च इति मां बहुधा प्राहुर्गुणभ्यतिकरे सति उद्धव उवाच गुणेषु वर्तमानो देहस्येष्वनपाभृता गुणैर्न बुध्यते देहे बध्यते वा कथं विभोः कथं वर्तेत विरहेर्कैर्वा ज्ञायेत लक्षणे किं भुञ्जितोत विमुच्ये सहितासीत याति वा एतदच्युत मे ब्रूहि प्रश्नं प्रश्नविदम्बर नित्यमुक्तो नित्यबद्ध एक एवेति मे भ्रमः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे भगवद्गीतासंवादे दशमोत्सवः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव श्याम नारायण हे मुकुंद लक्ष्मीपते केशव वासुदेव। ओम नमो भगवते वासुदेवाय।